जय जय श्री सुदर्शन। इदु श्री भूस्तुतिः स्टेप 2। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। सङ्कल्पकल्पलतिकाम् अवधिं क्षमायाः सङ्कल्पकल्पलतिकाम् अवधिं क्षमायाः सङ्कल्पकल्पलतिकाम् अवधिं क्षमायाः। स्वेच्छावराहमहिषीं सुलभानुकम्पाम् स्वेच्छावराहमहिषीं सुलभानुकम्पाम् स्वेच्छावराहमहिषीं सुलभानुकम्पाम्। विश्वस्य मातरमकिञ्चन कामधेनुं विश्वस्य मातरमकिञ्चन कामधेनुं विश्वस्य मातरमकिञ्चन कामधेनुं। विश्वम्भरामशरणः शरणं प्रपद्ये विश्वम्भरामशरणः शरणं प्रपद्ये विश्वम्भरामशरणः शरणं प्रपद्ये। त्वां व्याहृतिः प्रथमतः प्रणवः प्रियन्ते त्वां व्याहृतिः प्रथमतः प्रणवः प्रियन्ते त्वां व्याहृतिः प्रथमतः प्रणवः प्रियन्ते। संवेदयत्यखिलमन्त्रगणस्तमेव संवेदयत्यखिलमन्त्रगणस्तमेव संवेदयत्यखिलमन्त्रगणस्तमेव। इत्थं प्रतीतविभवामितरेष्विदानीम् इत्थं प्रतीतविभवामितरेष्विदानीम् इत्थं प्रतीतविभवामितरेष्विदानीम्। स्तोतुं यथावदवनेकैवार्हति त्वाम् स्तोतुं यथावदवनेकैवार्हति त्वाम् स्तोतुं यथावदवनेकैवार्हति त्वाम्। नित्यं हिताहितविपर्ययबद्धभावे नित्यं हिताहितविपर्ययबद्धभावे नित्यं हिताहितविपर्ययबद्धभावे। त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये। मुग्धाक्षरैरखिलधारिणि मोदमाना मुग्धाक्षरैरखिलधारिणि मोदमाना मुग्धाक्षरैरखिलधारिणि मोदमाना। मातस्तनन्धय धियं मयि वर्तयेथाः मातस्तनन्धय धियं मयि वर्तयेथाः मातस्तनन्धय धियं मयि वर्तयेथाः। सङ्कल्पकिङ्करचराचरचक्रवालम् सङ्कल्पकिङ्करचराचरचक्रवालम् सङ्कल्पकिङ्करचराचरचक्रवालम्। सर्वातिशायिनमनन्तशयस्य पुंसः सर्वातिशायिनमनन्तशयस्य पुंसः सर्वातिशायिनमनन्तशयस्य पुंसः। भूमानमात्मविभवैः पुनरुक्तयन्ति भूमानमात्मविभवैः पुनरुक्तयन्ति भूमानमात्मविभवैः पुनरुक्तयन्ति।
वाचामभूमिरपि भूमिरसि त्वमेका वाचामभूमिरपि भूमिरसि त्वमेका वाचामभूमिरपि भूमिरसि त्वमेका वेदस्तृणावधिविहारपरिच्छदं ते वेदस्तृणावधिविहारपरिच्छदं ते वेदस्तृणावधिविहारपरिच्छदं ते विश्वं चराचरतया व्यतिभिद्यमानम् विश्वं चराचरतया व्यतिभिद्यमानम् विश्वं चराचरतया व्यतिभिद्यमानम् अम्ब त्वदाश्रिततया परिपोषयन्ति अम्ब त्वदाश्रिततया परिपोषयन्ति अम्ब त्वदाश्रिततया परिपोषयन्ति विश्वम्भरस्य दयितासि तदेकनामा विश्वम्भरस्य दयितासि तदेकनामा विश्वम्भरस्य दयितासि तदेकनामा सर्वं सहेत्यवनिरित्यचलेति मातः सर्वं सहेत्यवनिरित्यचलेति मातः सर्वं सहेत्यवनिरित्यचलेति मातः विश्वम्भरेति विपुलेति वसुन्धरेति विश्वम्भरेति विपुलेति वसुन्धरेति विश्वम्भरेति विपुलेति वसुन्धरेति अन्यानि चान्यविमुखान्यभिधानवृत्त्या अन्यानि चान्यविमुखान्यभिधानवृत्त्या अन्यानि चान्यविमुखान्यभिधानवृत्त्या नामान्यमूनि कथयन्ति तवानुभावम् नामान्यमूनि कथयन्ति तवानुभावम् नामान्यमूनि कथयन्ति तवानुभावम् तापान् क्षिपन् प्रसविता सुमनो गणानाम् तापान् क्षिपन् प्रसविता सुमनो गणानाम् तापान् क्षिपन् प्रसविता सुमनो गणानाम् प्रच्छाय शीतलतलः प्रदिशन् फलानि प्रच्छाय शीतलतलः प्रदिशन् फलानि प्रच्छाय शीतलतलः प्रदिशन् फलानि त्वत्सङ्गमाद्भवति माधविलब्धपोषः त्वत्सङ्गमाद्भवति माधविलब्धपोषः त्वत्सङ्गमाद्भवति माधविलब्धपोषः शाखाशतैरधिगतो हरिचन्दनोऽसौ शाखाशतैरधिगतो हरिचन्दनोऽसौ शाखाशतैरधिगतो हरिचन्दनोऽसौ स्मेरेण वर्धितरसस्य मुखेन्दुना ते स्मेरेण वर्धितरसस्य मुखेन्दुना ते स्मेरेण वर्धितरसस्य मुखेन्दुना ते निस्पन्दतां विजहतो निजया प्रकृत्या निस्पन्दतां विजहतो निजया प्रकृत्या निस्पन्दतां विजहतो निजया प्रकृत्या विश्रान्तिभूमिरसि तत्त्वतरङ्गपङ्क्तेः विश्रान्तिभूमिरसि तत्त्वतरङ्गपङ्क्तेः विश्रान्तिभूमिरसि तत्त्वतरङ्गपङ्क्तेः वेलेव विष्णुजलधेरपृथग्भवन्ति वेलेव विष्णुजलधेरपृथग्भवन्ति
वेलेव विष्णुजलधेरपृथग्भवन्ति स्वाभाविकेव सुमतिश्रुतिभिर्विभाव्ये स्वाभाविकेव सुमतिश्रुतिभिर्विभाव्ये स्वाभाविकेव सुमतिश्रुतिभिर्विभाव्ये पत्युर्महिम्नि भवतीं प्रतिपन्नवासां पत्युर्महिम्नि भवतीं प्रतिपन्नवासां पत्युर्महिम्नि भवतीं प्रतिपन्नवासां शङ्के विमानवहनप्रतिमासमानाः शङ्के विमानवहनप्रतिमासमानाः शङ्के विमानवहनप्रतिमासमानाः स्तम्भेरमप्रभृतयोऽपि वहन्ति सत्त्वाः स्तम्भेरमप्रभृतयोऽपि वहन्ति सत्त्वाः स्तम्भेरमप्रभृतयोऽपि वहन्ति सत्त्वाः सम्भावयन्मधुरिपुः प्रणयानुरोधात् सम्भावयन्मधुरिपुः प्रणयानुरोधात् सम्भावयन्मधुरिपुः प्रणयानुरोधात् वक्षस्थलेन वरुणालय राजकन्यां वक्षस्थलेन वरुणालय राजकन्यां वक्षस्थलेन वरुणालय राजकन्यां विश्वम्भरे बहुमुखप्रतिपन्नभोगः विश्वम्भरे बहुमुखप्रतिपन्नभोगः विश्वम्भरे बहुमुखप्रतिपन्नभोगः शेषात्मना तु भवतीं शिरसा दधाति शेषात्मना तु भवतीं शिरसा दधाति शेषात्मना तु भवतीं शिरसा दधाति क्रीडावराहदयिते कृतिनः क्षितीन्द्राः क्रीडावराहदयिते कृतिनः क्षितीन्द्राः क्रीडावराहदयिते कृतिनः क्षितीन्द्राः सङ्क्रन्दनस्तदितरेऽपि दिशामधीशाः सङ्क्रन्दनस्तदितरेऽपि दिशामधीशाः सङ्क्रन्दनस्तदितरेऽपि दिशामधीशाः आमोदयन्ति भुवनान्यलिकाश्रितानाम् आमोदयन्ति भुवनान्यलिकाश्रितानाम् आमोदयन्ति भुवनान्यलिकाश्रितानाम् अम्ब त्वदङ्घ्रिरजसां परिणामभेदैः अम्ब त्वदङ्घ्रिरजसां परिणामभेदैः अम्ब त्वदङ्घ्रिरजसां परिणामभेदैः भूतेषु यत्त्वदभिमानविशेषपात्रम् भूतेषु यत्त्वदभिमानविशेषपात्रम् भूतेषु यत्त्वदभिमानविशेषपात्रम् पोषं तदेव भजतीति विभावयन्तः पोषं तदेव भजतीति विभावयन्तः पोषं तदेव भजतीति विभावयन्तः भूतं प्रभूतगुणपञ्चकमाद्यमेतत् भूतं प्रभूतगुणपञ्चकमाद्यमेतत् भूतं प्रभूतगुणपञ्चकमाद्यमेतत्
प्रायो निदर्शनतया प्रतिपादयन्ति प्रायो निदर्शनतया प्रतिपादयन्ति प्रायो निदर्शनतया प्रतिपादयन्ति कान्तस्तवैष करुणा जलधिः प्रजानाम् कान्तस्तवैष करुणा जलधिः प्रजानाम् कान्तस्तवैष करुणा जलधिः प्रजानाम् आज्ञातिलङ्घनवशादुपजातरोषः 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 अह्नाय विश्वजननि क्षमया भवत्या अह्नाय विश्वजननि क्षमया भवत्या अह्नाय विश्वजननि क्षमया भवत्या सर्वाबगाहनसहामुपयात्यवस्थाम् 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 आश्वासनाय जगतां पुरुषे परस्मिन् आश्वासनाय जगतां पुरुषे परस्मिन् आश्वासनाय जगतां पुरुषे परस्मिन् आपन्नरक्षणदशामभिनेतु कामे आपन्नरक्षणदशामभिनेतु कामे आपन्नरक्षणदशामभिनेतु कामे अन्तर्हितेतरगुणादबला स्वभावात् अन्तर्हितेतरगुणादबला स्वभावात् अन्तर्हितेतरगुणादबला स्वभावात् औदन्वते पयसि मज्जनमभ्यनैषीः औदन्वते पयसि मज्जनमभ्यनैषीः औदन्वते पयसि मज्जनमभ्यनैषीः पूर्वं वराहवपुषा पुरुषोत्तमेन पूर्वं वराहवपुषा पुरुषोत्तमेन पूर्वं वराहवपुषा पुरुषोत्तमेन प्रीतेन भोगिसदने समुदीक्षितायाः प्रीतेन भोगिसदने समुदीक्षितायाः प्रीतेन भोगिसदने समुदीक्षितायाः पादाहताः प्रलयवारिधयस्तवासन् पादाहताः प्रलयवारिधयस्तवासन् पादाहताः प्रलयवारिधयस्तवासन् उद्वाहमङ्गलविधे रुचिता मृदङ्गाः उद्वाहमङ्गलविधे रुचिता मृदङ्गाः उद्वाहमङ्गलविधे रुचिता मृदङ्गाः व्योमातिलङ्घिनि विभोः प्रलयाम्बुराशौ व्योमातिलङ्घिनि विभोः प्रलयाम्बुराशौ व्योमातिलङ्घिनि विभोः प्रलयाम्बुराशौ वेषन्तलेश इव मातुमशक्यमूर्तेः वेषन्तलेश इव मातुमशक्यमूर्तेः वेषन्तलेश इव मातुमशक्यमूर्तेः सद्यः समुद्रवसने सरसैरकार्षीः सद्यः समुद्रवसने सरसैरकार्षीः सद्यः समुद्रवसने सरसैरकार्षीः आनन्दसागरमपारमपाङ्गपातैः आनन्दसागरमपारमपाङ्गपातैः
आनन्दसागरमपारमपाङ्गपातैः दंश्राविदारितमहासुरशोणिताङ्कैः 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 अङ्घैः प्रियस्तव दधे परिरम्भलीलाम् अङ्घैः प्रियस्तव दधे परिरम्भलीलाम् अङ्घैः प्रियस्तव दधे परिरम्भलीलाम् सा ते पयोधिजलकेलिसमुत्थितायाः सा ते पयोधिजलकेलिसमुत्थितायाः सा ते पयोधिजलकेलिसमुत्थितायाः सैरन्ध्रिकेव विदधे नवमङ्गरागम् सैरन्ध्रिकेव विदधे नवमङ्गरागम् सैरन्ध्रिकेव विदधे नवमङ्गरागम् अन्योन्यसंवलनजृम्भिततूर्यघोषैः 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 संवर्तसिन्धुसलिलैर्विहिताभिषेका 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 एकातपत्रयसि विश्वमिदं गुणैः स्वैः एकातपत्रयसि विश्वमिदं गुणैः स्वैः एकातपत्रयसि विश्वमिदं गुणैः स्वैः अध्यास्य भर्तुरधिकोन्नतमं सपीठम् अध्यास्य भर्तुरधिकोन्नतमं सपीठम् अध्यास्य भर्तुरधिकोन्नतमं सपीठम् भर्तुस्तमालरुचिरे भुजमध्यभागे भर्तुस्तमालरुचिरे भुजमध्यभागे भर्तुस्तमालरुचिरे भुजमध्यभागे पर्यायमौक्तिकवती पृषतैः पयोधेः पर्यायमौक्तिकवती पृषतैः पयोधेः पर्यायमौक्तिकवती पृषतैः पयोधेः तापानुबन्धशमनी जगतां त्रयाणां तापानुबन्धशमनी जगतां त्रयाणां तापानुबन्धशमनी जगतां त्रयाणां तारापथे स्फुरसि तारकिता निषेव तारापथे स्फुरसि तारकिता निषेव तारापथे स्फुरसि तारकिता निषेव आसक्तवासवशरासनपल्लवैस्त्वाम् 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 संवृद्धये शुभतटिद्गुणजालरम्यैः संवृद्धये शुभतटिद्गुणजालरम्यैः संवृद्धये शुभतटिद्गुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतोयैः देवेश दिव्यमहिषीं धृतसिन्धुतोयैः देवेश दिव्यमहिषीं धृतसिन्धुतोयैः जीमूतरत्नकलशैरभिषिञ्चति द्यौः जीमूतरत्नकलशैरभिषिञ्चति द्यौः जीमूतरत्नकलशैरभिषिञ्चति द्यौः आविर्मदैरमरदन्तिभिरुह्यमानाम्
आविर्मदैरमरदन्तिभिरुह्यमानाम् आविर्मदैरमरदन्तिभिरुह्यमानाम् रत्नाकरेण रुचिरां रशनागुणेन रत्नाकरेण रुचिरां रशनागुणेन रत्नाकरेण रुचिरां रशनागुणेन मातस्त्रिलोकजननीं वनमालिनीं त्वां मातस्त्रिलोकजननीं वनमालिनीं त्वां मातस्त्रिलोकजननीं वनमालिनीं त्वां मायावराहमहिषीम् अवयन्ति सन्तः मायावराहमहिषीम् अवयन्ति सन्तः मायावराहमहिषीम् अवयन्ति सन्तः निष्कण्टकप्रशमयोगनिषेवनीयाम् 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 छायाविशेषपरिभूतसमस्ततापाम् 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 स्वर्गापवर्गसरणिं भवतीमुषन्ति स्वर्गापवर्गसरणिं भवतीमुषन्ति स्वर्गापवर्गसरणिं भवतीमुषन्ति स्वच्छन्दसूकरवधूमवधूतपङ्काम् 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 गण्डोज्ज्वलां गहनकुन्तलदर्शनीयाम् गण्डोज्ज्वलां गहनकुन्तलदर्शनीयाम् गण्डोज्ज्वलां गहनकुन्तलदर्शनीयाम् शैलस्तनीं तरलनिर्झरलम्बहाराम् शैलस्तनीं तरलनिर्झरलम्बहाराम् शैलस्तनीं तरलनिर्झरलम्बहाराम् श्यामां स्वतस्त्रियुगसूकरगेहिनि त्वम् श्यामां स्वतस्त्रियुगसूकरगेहिनि त्वम् श्यामां स्वतस्त्रियुगसूकरगेहिनि त्वम् व्यक्तिं समुद्रवसनामुभयीं बिभर्षीं व्यक्तिं समुद्रवसनामुभयीं बिभर्षीं व्यक्तिं समुद्रवसनामुभयीं बिभर्षीं निस्संशयैर्निगमसीमनिविष्णुपत्नी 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 प्रख्यापितं भ्रुमुखैर्मुनिभिः प्रतीतैः प्रख्यापितं भ्रुमुखैर्मुनिभिः प्रतीतैः प्रख्यापितं भ्रुमुखैर्मुनिभिः प्रतीतैः पश्यन्त्यनन्यपरधीरसंस्कृतेन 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 सन्तः समाधिनयनेन तवानुभावम् सन्तः समाधिनयनेन तवानुभावम् सन्तः समाधिनयनेन तवानुभावम् सञ्चोदिता करुणया चतुरः पुमर्थान् सञ्चोदिता करुणया चतुरः पुमर्थान्
संचोदिता करुणया चतुरः पुमर्थान् व्यातन्वती विविधमन्त्रगणोपगीता व्यातन्वती विविधमन्त्रगणोपगीता व्यातन्वती विविधमन्त्रगणोपगीता संचिन्त्य वसुमतिस्थिरभक्तिबन्धैः संचिन्त्य वसुमतिस्थिरभक्तिबन्धैः संचिन्त्य वसुमतिस्थिरभक्तिबन्धैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः क्रीडागृहीतकमलादिविशेषचिह्नाम् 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 विश्रानिताभयकरां वसुधे सभूतिम् विश्रानिताभयकरां वसुधे सभूतिम् विश्रानिताभयकरां वसुधे सभूतिम् दौर्गत्यदुर्विषविनाशसुधानदीं त्वाम् दौर्गत्यदुर्विषविनाशसुधानदीं त्वाम् दौर्गत्यदुर्विषविनाशसुधानदीं त्वाम् सञ्चिन्तयन् हि लभते धनदाधिकारम् सञ्चिन्तयन् हि लभते धनदाधिकारम् सञ्चिन्तयन् हि लभते धनदाधिकारम् उद्वेलकल्मषपरं परितादमर्षात् उद्वेलकल्मषपरं परितादमर्षात् उद्वेलकल्मषपरं परितादमर्षात् उत्तंसितेन हरिमञ्जलिनाप्यधृष्यम् उत्तंसितेन हरिमञ्जलिनाप्यधृष्यम् उत्तंसितेन हरिमञ्जलिनाप्यधृष्यम् आकस्मिकोऽयमधिगम्य यतिप्रजानाम् आकस्मिकोऽयमधिगम्य यतिप्रजानाम् आकस्मिकोऽयमधिगम्य यतिप्रजानाम् अम्ब त्वदीयकरुणापरिणाम एव अम्ब त्वदीयकरुणापरिणाम एव अम्ब त्वदीयकरुणापरिणाम एव प्रत्येकमब्दनियुतैरपि दुर्व्यपोहात् प्रत्येकमब्दनियुतैरपि दुर्व्यपोहात् प्रत्येकमब्दनियुतैरपि दुर्व्यपोहात् प्राप्ते विपाकसमये जनितानुतापात् प्राप्ते विपाकसमये जनितानुतापात् प्राप्ते विपाकसमये जनितानुतापात् नित्यापराधनिवहाच्चकितस्य जन्तोः नित्यापराधनिवहाच्चकितस्य जन्तोः नित्यापराधनिवहाच्चकितस्य जन्तोः गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वम् गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वम् गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वम् त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे
संसारतन्त्रवहनेन विलम्बमाने संसारतन्त्रवहनेन विलम्बमाने संसारतन्त्रवहनेन विलम्बमाने रक्षाविधौ तनुभृतामनघानुकम्पा रक्षाविधौ तनुभृतामनघानुकम्पा रक्षाविधौ तनुभृतामनघानुकम्पा मातः स्वयं वितनुषे महतीमपेक्षाम् मातः स्वयं वितनुषे महतीमपेक्षाम् मातः स्वयं वितनुषे महतीमपेक्षाम् धर्मद्रुहं सकलदुष्कृतिसार्वभौमम् धर्मद्रुहं सकलदुष्कृतिसार्वभौमम् धर्मद्रुहं सकलदुष्कृतिसार्वभौमम् आत्मानभिज्ञमनुतापलवोज्झितं माम् आत्मानभिज्ञमनुतापलवोज्झितं माम् आत्मानभिज्ञमनुतापलवोज्झितं माम् वैतानसूकरपतेश्चरणारविन्दे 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 सर्वं सखेननु समर्पयितुं क्षमा त्वम् सर्वं सखेननु समर्पयितुं क्षमा त्वम् सर्वं सखेननु समर्पयितुं क्षमा त्वम् तापत्रयीं निरवधिं भवती दयार्द्राः तापत्रयीं निरवधिं भवती दयार्द्राः तापत्रयीं निरवधिं भवती दयार्द्राः संसारघर्मजनितां सपदि क्षिपन्तः संसारघर्मजनितां सपदि क्षिपन्तः संसारघर्मजनितां सपदि क्षिपन्तः मातर्भजन्तु मधुरामृतवर्षमैत्रीम् मातर्भजन्तु मधुरामृतवर्षमैत्रीम् मातर्भजन्तु मधुरामृतवर्षमैत्रीम् मायावराहदयिते मयिते कटाक्षाः मायावराहदयिते मयिते कटाक्षाः मायावराहदयिते मयिते कटाक्षाः पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामं पन्नगसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् वामं पन्नगसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् वामं पन्नगसार्वभौमसदृशं पर्यङ्कयन्ती भुजम् पौत्रस्पर्शलसत्कपोलफलका फुल्लारविन्देक्षणा पौत्रस्पर्शलसत्कपोलफलका फुल्लारविन्देक्षणा पौत्रस्पर्शलसत्कपोलफलका फुल्लारविन्देक्षणा सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः
अस्येषाना जगत इति या श्रूयते विष्णुपत्नी अस्येषाना जगत इति या श्रूयते विष्णुपत्नी अस्येषाना जगत इति या श्रूयते विष्णुपत्नी तस्यास्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या तस्यास्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या तस्यास्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या श्रद्धा भक्ति प्रचय गुरुणा चेतसा संस्तुवानः श्रद्धा भक्ति प्रचय गुरुणा चेतसा संस्तुवानः श्रद्धा भक्ति प्रचय गुरुणा चेतसा संस्तुवानः यद्यत्काम्यं सपदि लभते तत्र तत्र प्रतिष्ठाम् यद्यत्काम्यं सपदि लभते तत्र तत्र प्रतिष्ठाम् यद्यत्काम्यं सपदि लभते तत्र तत्र प्रतिष्ठाम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वादित्विपशिरोभङ्ग पञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि श्रीमते निगमान्तमहादेशिकाय नमः।